भूयोरयुमिदस्य वर्धयन्नभिन्नखिल्येन दाध देवयुम् नदानाशन्ति नदाभाजितस्कारो नासामामित्रोऽव्यचिरादाधर्षति देवांश्चयाभिर्यजते ददादिदज्योगित्ताभिः सजते गोपादिः सह यदा अनुगावो वर्तस्य विचारन्ति यज्वानः गावो भगो गाव इन्द्रो मे अच्छान् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जानाथ इन्द्र इच्छामि धृदामनासा चिदिन्द्रम् योऽयं गावो मे दयसा कृषञ्जेद श्रीरञ्जत्कृणुथा सुप्रतीकम् भद्रं ग्रहं क्रेणुत भद्रवाचो बृहद्वो वया उच्यते सभासो प्रजावाचे सुवयवा संवृधन्ते शुद्धा अपस्व प्रमाणे वृधन्ते मामत्रेण एतदमागजं सपरे वाहयति रुद्रस्यावृत्याः उपेदमो भवद्गानमासु दोषोपावृत्यता शिवमन्तरिक्षन्द्यौर्णा देव्यभायन्नास्तो शिवादिश प्रदिशा उद्दिशो नापो विद्युतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः।